ॐ सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतः स्मृत्वा त्यतिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् हुतामृतत्वशेषानो जदन्ने नातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादूर्ध्व उदयत्पुरुषः पादोस्येहा भवत् पुनः ततो विक्वं विक्रामत्सासनान् सने अभि ततो विराड जायत विराजो अधिपुरुषः सजातो अत्यरिच्यत पश्चात् भूमिमतो पुरः तस्मात् सर्वभूतः संवृतं बृहदाज्यम् पशुस्ताश्चक्रे वायव्यानारण्य ग्राम्याश्च जे तस्मात् सर्वभूतारिचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजुतस्माद्दजायत तस्मात् स्वा अजायन्त जे केचोभया ततः गावो जज्ञिरे तस्मात् अजावयः तं जदनम्बरहि किपोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्य ऋषयश्च जे तत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु ततश्चैश्चः पद्भ्यां गुंसूत्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखा अग्निरजायत नाभ्य आसीदन्तरिक्षगुं सहिष्णोद्यौः समवर्तत पद्भ्यां भूमिर्देशः श्रोत्रां तथा लोकान् अकल्पयन् तत्पुरुषेण हविका देवाजज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीक्मद्मः शरद्धविः सप्तास्यासन् परिदयस्त्रिः सप्तसमिधः कृताः देवा चिद्दिगन्तन्वानाम् अबध्नन् पुरुषं पशुम् यज्ञेन यज्ञमयजन्त देवास्तानि निप्रथमान्यासन् तेहनाकं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतः स्मृत्वा त्यतिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् हुतामृतत्वशेषानो जदन्ने नातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादूर्ध्व उदयत्पुरुषः पादोस्येहा भवत् पुनः ततो विक्वं विक्रामत्सासनान् सने अभि ततो विराड जायत विराजो अधिपुरुषः सजातो अत्यरिच्यत पश्चात् भूमिमतो पुरः तस्मात् सर्वभूतः संवृतं बृहदाज्यम् पशुस्ताश्चक्रे वायव्यानारण्य ग्राम्याश्च जे तस्मात् सर्वभूतारिचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजुतस्माद्दजायत तस्मात् स्वा अजायन्त जे केचोभया ततः गावो जज्ञिरे तस्मात् अजावयः तं जदनम्बरहि किपोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्य ऋषयश्च जे तत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु ततश्चैश्चः पद्भ्यां गुंसूत्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो
अजायत श्रोत्राद्वायुश्च प्राणश्च मुखा अग्निरजायत नाभ्य आसीदन्तरिक्षगुं शेष्णोद्यौः समवर्तत पद्भ्यां भूमिर्तिसः श्रोत्रां तथा लोकान् अकल्पयन् तत्पुरुषेण हविखा देवाजज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीक्मद्मः शरद्धविः सप्तास्यासन् परिदयस्त्रिः सप्तसमिधः कृताः देवाचिद्दिगन्तन्वानाम् अपद्नन् पुरुखं पशुम् यज्ञेन यज्ञमयजन्त देवास्तानि निप्रथमान्यासन्न तेहनाकं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतः स्मृत्वात्यतिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् हुतामृतत्वशेषानो जदन्ने नातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्ध्व उदयत्पुरुषः पादोश्चेहा भवत् पुनः ततो विक्वं विक्रामत्सासनान् सने अभि ततो विराड जायत विराजो अधिपुरुषः सजातो अत्यरिच्यत पश्चात् भूमिमतो पुरः तस्मात् सर्वभूतः संवृतं पृखदाजम् पशुस्ताश्चक्रे वायव्यानारण्य ग्राम्याश्च जे तस्माज्जज्ञाः सर्वभूतारिचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजुतस्माद्दजायत तस्मादस्वा अजायन्त जे केचोभया ततः गावो जज्ञिरे तस्माज्जाता अजावयः तं जज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च जे तत्पुरुषं व्यदधुः कथिता व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु ततश्चैश्चः पद्भ्यां गुंसूत्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखा अग्निरजायत नाभ्य आसीदन्तरिक्षगुं शेष्णोद्यौः समवर्तत पद्भ्यां भूमिर्तिसः श्रोत्रां तथा लोकान् अकल्पयन् तत्पुरुषेण हविखा देवाजज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीक्मद्मः शरद्धविः सप्तास्यासन् परिदयस्त्रिः सप्तसमिधः कृताः देवाचिद्दिगन्तन्वानाम् अपद्नन् पुरुखं पशुम् यज्ञेन यज्ञमयजन्त देवास्तानि निप्रथमान्यासन्न तेहनाकं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतः स्मृत्वात्यतिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् हुतामृतत्वशेषानो जदन्ने नातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्ध्व उदयत्पुरुषः पादोश्चेहा भवत् पुनः ततो विक्वं विक्रामत्सासनान् सने अभि ततो विराड जायत विराजो अधिपुरुषः सजातो अत्यरिच्यत पश्चात् भूमिमतो पुरः तस्मात् सर्वभूतः संवृतं पृखदाजम्
कृतदाजम् पशुस्ताश्चक्रे वायव्यानारण्य ग्राम्याश्च जे तस्माज्जज्ञाः सर्वहुतानि च सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मादजायत तस्मादस्वा अजायन्त जे केचोभया ततः गावो जज्ञिरे तस्माज्जाता अजावयः तं जदनम्बरहि किप्रोक्षन् पुरुकं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च जे तत्पुरुकं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु ततश्चैश्चः पद्भ्यां गुंसूत्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखा अग्निरजायत नाभ्या आसीदन्तरिक्षगुंसिष्णोद्यौः समवर्तत पद्भ्यां भूमिर्देशः श्रोत्रां तथा लोकान् अकल्पयन् तत्पुरुषेण हविका देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीक्मद्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा चिद्दिगन्तन्वानाम् अबध्नन् पुरुखं पशुम् यज्ञेन चित्नमयजन्त देवास्तानि निप्रथमान्यासन् तेहनाकं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतस्पृत्वात्यतिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् हुतामृतत्वशेषानो जदन्ने नातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवे त्रिपादूर्ध्व उदयत्पुरुषः पादोऽस्येहा भवत् पुनः ततो विक्वं विक्रामत्सासनान् सने अभि ततो विराड जायत विराजो अधिपुरुषः सजातो अत्यरिच्यत पश्चात् भूमिमतो पुरः तस्माच्चज्ञाः सर्वभूतः संवृतं पृखदाजम् पशुस्ताश्चक्रे वायव्यानारण्य ग्राम्याश्च जे तस्माज्जज्ञाः सर्वहुतानि च सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मादजायत तस्मादस्वा अजायन्त जे केचोभया ततः गावो जज्ञिरे तस्माज्जाता अजावयः तं जदनम्बरहि किप्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च जे तत्पुरुखं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु ततश्चैश्चः पद्भ्यां गुंसूत्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखा अग्निरजायत नाभ्या आसीदन्तरिक्षगुंसिष्णोद्यौः समवर्तत पद्भ्यां भूमिर्देशः श्रोत्रां तथा लोकान् अकल्पयन् तत्पुरुषेण हविका देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीक्मद्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा चिद्दिगन्तन्वानाम् अबध्नन् पुरुखं पशुम् यज्ञेन चित्नमयजन्त देवास्तानि निप्रथमान्यासन् तेहनाकं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्रपात
स भूमिगुं सर्वतः स्मृत्वात्यतिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् हुतामृतत्वशेषानो जदन्ने नातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्ध्व उदयत्पुरुषः पादोश्चेहा भवत् पुनः ततो विक्वं विक्रामत्सासनान् सने अभि ततो विराड जायत विराजो अधिपुरुषः सजातो अत्यरिच्यत पश्चात् भूमिमतो पुरः तस्मात् सर्वभूतः संवृतं पृखदाजम् पशुस्ताश्चक्रे वायव्यानारण्य ग्राम्याश्च जे तस्माज्ज्ञाः सर्वभूतारिचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजुतस्माद्दजायत तस्मादस्वा अजायन्त जे केचोभया ततः गावोह जज्ञिरे तस्माज्जाता अजावयः तं जज्ञम्बरहि किप्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च जे तत्पुरुषं व्यदधुः कथिता व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु ततश्चद्वैश्चः पद्भ्यां गुंसूत्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखा अग्निरजायत नाभ्या आसीदन्तरिक्षगुं शेष्णोद्यौः समवर्तत पद्भ्यां भूमिर्देशः श्रोत्रां तथा लोकान् अकल्पयन् तत्पुरुषेण हविका देवाजज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीक्मद्मः शरद्धविः सप्तास्यासन् परिदयस्त्रिः सप्तसमिधः कृताः देवाचिद्दिगन्तन्वानाम् अबध्नन् पुरुषं पशुम् यज्ञेन यज्ञमयजन्त देवास्तानि निप्रथमान्यासन् तेहनाकं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतः स्मृत्वात्यतिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् हुतामृतत्वशेषानो जदन्ने नातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्ध्व उदयत्पुरुषः पादोश्चेहा भवत् पुनः ततो विक्वं विक्रामत्सासनान् सने अभि ततो विराड जायत विराजो अधिपुरुषः सजातो अत्यरिच्यत पश्चात् भूमिमतो पुरः तस्माज्ज्ञाः सर्वभूतः संवृतं पृखदाजम् पशुस्ताश्चक्रे वायव्यानारण्य ग्राम्याश्च जे तस्माज्ज्ञाः सर्वभूतारिचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजुतस्माद्दजायत तस्मादस्वा अजायन्त जे केचोभया ततः गावोह जज्ञिरे तस्माज्जाता अजावयः तं जज्ञम्बरहि किप्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च जे तत्पुरुषं व्यदधुः कथिता व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु ततश्चद्वैश्चः पद्भ्यां गुंसूत्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत
अजायत श्रोत्राद्वायुश्च प्राणश्च मुखा अग्निरजायत नाभ्या आसीदन्तरिक्षगुं शेष्णोद्यौः समवर्तत पद्भ्यां भूमिर्देशः श्रोत्रां तथा लोकान् अकल्पयन् यत्पुरुषेण हविका देवाजज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीक्मद्मः शरद्धविः सप्तास्यासन् परिदयस्त्रिः सप्तसमिधः कृताः देवाचिद्दिगन्तन्वानाम् अबध्नन् पुरुखं पशुम् यज्ञेन यज्ञमयजन्त देवास्तानि निप्रथमान्यासन्न तेहनाकं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतः स्मृत्वात्यतिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् हुतामृतत्वशेषानो जदन्ने नातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादोद्व उदयत्पुरुषः पादोस्येहा भवत् पुनः ततो विक्वं विक्रामत्सासनान् सने अभि ततो विराड जायत विराजो अधिपुरुषः सजातो अत्यरिच्यत पश्चात् भूमिमतो पुरः तस्माच्चज्ञाः सर्वभूतः संवृतं बृहदाज्यम् पशुस्ताश्चक्रे वायव्यानारण्य ग्राम्याश्च जे तस्माज्जज्ञाः सर्वभूतरिचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजायत तस्मादस्वा अजायन्त जे केचोभया ततः गावो जज्ञिरे तस्माज्जाता अजावयः तं जज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च जे तत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु ततश्चैश्चः पद्भ्यां गुंशूद्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखा अग्निरजायत नाभ्या आसीदन्तरिक्षगुं शेष्णोद्यौः समवर्तत पद्भ्यां भूमिर्देशः श्रोत्रां तथा लोकान् अकल्पयन् यत्पुरुषेण हविका देवाजज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीक्मद्मः शरद्धविः सप्तास्यासन् परिदयस्त्रिः सप्तसमिधः कृताः देवाचिद्दिगन्तन्वानाम् अबध्नन् पुरुखं पशुम् यज्ञेन यज्ञमयजन्त देवास्तानि निप्रथमान्यासन्न तेहनाकं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः।